ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಗುರುವಾರದ ಈ ದಿನವು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿಯಾದದ್ದು ಏಕೆಂದರೆ ಇಂದು ಗುರುವಾರದ ದಿನ ಬ್ರಹ್ಮಯೋಗ ಬಂದಿದೆ ಈ ದಿನ ನಾವು ಶ್ರೀ ಗುರುರಾಯರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಗುರುರಾಯರ ಮಹಾನ್ ಶಿಷ್ಯರಾದ ಗುರು ಅಪ್ಪಣ್ಣಾಚಾರ್ಯರು ಬರೆದಿರುವುದು ಮತ್ತು ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ರಾಘವೇಂದ್ರ ಮಂಗಳಾಷ್ಟಕ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಪ್ರತಿ ಗುರುವಾರ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಅನೇಕ ಜನ್ಮಗಳ ಪಾಪ ತಕ್ಷಣ ನಾಶವಾಗುತ್ತದೆ ಸ್ಮರಣೆ ಶಕ್ತಿ ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಉತ್ತಮ ಆಯುಷ್ಯ ಮತ್ತು ಆರೋಗ್ಯ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಸಕಲ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಜೀವನ ಪೂರ್ತಿ ಶುಭ ಘಟನೆಗಳೇ ನಡೆಯುತ್ತವೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ನೀವು ಮೀನು ತಿನ್ನುವವರಾದರೆ ಅದರ ಜೊತೆ ಅವಶ್ಯವಾಗಿ ಸ್ವಲ್ಪ ಜೀರಿಗೆ ಮತ್ತು ನಿಂಬೆಹಣ್ಣನ್ನು ತಿನ್ನಿ ಏಕೆಂದರೆ ಜೀರಿಗೆ ಹಾಗೂ ನಿಂಬೆಹಣ್ಣಿನ ರಸ ಜೀರ್ಣಶಕ್ತಿಯನ್ನು ಹೆಚ್ಚಿಸುತ್ತದೆ ಇಷ್ಟೇ ಅಲ್ಲದೆ ನಿಂಬೆಹಣ್ಣಿನ ರಸದಿಂದ ಮೀನಿನ ಮುಳ್ಳು ಹೊಟ್ಟೆಗೆ ಹೋಗಿದ್ದರೂ ಕೂಡ ಅದರಿಂದ ಸಮಸ್ಯೆ ಉಂಟಾಗುವುದಿಲ್ಲ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರ ಶ್ರವಣ ಮಾಡುವಾಗ ಕಾಪಾಡಿ ಗುರುದೇವಾ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ಸದ್ಯಹ ಪಾಪಹಂ ಸ್ವเสವಿ ವಿದುಶಾಂ ಭಕ್ತ್ಯೈತದಾಭಾಷಿತಂ ಭಕ್ತ್ಯವಕ್ತಿಸು ಸಂಪದಂ ಶುಭಪ್ರದಂ ದೀರ್ಘಾಯುರಾರೋಗ್ಯಕಂ सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवि विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवि विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्ति सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या भक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी स्वसेविदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी स्वसेविदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी स्वसेविदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी स्वसेविदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी स्वसेविदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषाम् भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषाम् भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषाम् भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषाम् भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवि विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषाम् भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषाम् भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवि विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवि विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्ति सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्ति सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी स्वसेविदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिसु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या भक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या भक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिसु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी स्वसेविदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी स्वसेविदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या भक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेविदुषां भक्त्यैतदा भाषितं भक्त्या वक्तिसु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषाम् भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषाम् भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदम् शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवि विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या भक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी स्वसेविदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदं दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदाभाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषां भक्त्यैतदा भाषितम् भक्त्या वक्तिषु सम्पदं शुभप्रदम् दीर्घायुरारोग्यकम् सद्यः पापहं स्वसेवी विदुषाम् भक्त्यैतदाभाषितम् भक्त्या भक्ति शुभप्रदं शुभप्रदम् दीर्घायुरारोगकम्